नमो नमः। एमए क्लासिक्स चतुर्थ सेमेस्टर परीक्षायाः सप्तम पत्रस्य पाठ्यक्रमे वर्तते परिभाषेन्दु शेखरः। अस्मिन् आनलाइन शिक्षण कार्यक्रमे इयं श्रवण सामग्री डॉक्टर बहुरन सिंह पटेल माध्यमेन प्रस्तुयते। परिभाषा वर्तते पूर्व पर नित्य अंतरंग अपवादानां उत्तरोत्तरं बलियः। पूर्व पर नित्य अंतरंग अपवाद शास्त्रेषु उत्तरोत्तरं शास्त्रं बलवत्तरं बलवत्तमं वेति यथायोग्यं योज्यम्। पूर्वात् परम शास्त्रं बलवत्तरं इति योज्यते। पूर्व पर नित्येषु नित्यं बलवत्तमं इति योज्यम्। यद्यपि परिभाषायां बलिय इति उक्तं तत्र द्विवचन विभज्य उपपदे तरबीय सुवनौ इत्यनेन द्विवचने एव तद्विधानात् पूर्वपरयोः परं बलिय इत्यत्र एव तत्सम्बन्धो निर्वहति। पूर्वपर नित्य अन्तरङ्गेषु अन्तरङ्गं बलिय इति अन्वयो न सङ्गच्छते। तत्र बहुषु प्रकर्षत्वबोधाय अतिशायने तमप इष्ठनौ इति इष्ठन प्रत्ययस्येव योग्यत्वात्। तथापि पूर्वपरयोः परं बलिय इति प्राथम्यात् उक्तम्। विपरिणामेन अन्यत्र बलिष्ठम् इति योजनीयम्। किञ्च लोके इयं यसुन्निष्ठन् प्रत्ययोः प्रयोगसाङ्कर्यं दृश्यते। अत एव पुत्रद्वये अपि प्रथमस्य कृते ज्येष्ठो अयं मे पुत्र इति व्यवहारः अथवा पूर्वपरयोः परं बलियः पूर्वनित्ययोः नित्यः बलियः परनित्ययोश्च नित्यं बलिय इति योग्यमकम्। प्रकल्प्य अन्वयः कार्यः उत्तरोत्तरम् इत्यत्र आनुपूर्वे द्वे वाच्ये इति वचनेन अत्र द्वित्वं। पूर्वात् परं बलवत् इत्यत्र किं बीजम् इति आकाङ्क्षायामाह विप्रतिषेधशास्त्रादित्यादि। अयमभिप्रायः पूर्वात् परं बलियः विप्रतिषेधसूत्र आरम्भसामर्थ्यात्। अत एव तत्र पश्यतु यत् वृक्षेभ्य इत्यत्र सूपि च इति दीर्घे बाधित्वा परत्वात् बहुवचने झल्येत इति एत्वम्। अत्र सूपि च अनेन दीर्घः भवति, बहुवचने झल्येत अनेन एत्वं भवति। तथा च यद्यपि रामा इत्यत्र एव दीर्घ प्राप्तिः भवति तथा च रामेषु इत्यत्र दीर्घ अप्राप्तिः भवति। इत्थम् एव रामेषु इत्यत्र एत्वं प्राप्ति भवति तथा च अप्राप्तिस्थलं वर्तते रामाय। अनन्तरं वर्तते यत् परात् नित्यं बलवत् भवति। परात् नित्यं बलवत् कथं भवति? यत् यथा तुदति ऋणद्धि इत्यादौ परमपि लघुपदगुणं बाधित्वा तुदादिभ्यः स रुदादिभ्यः स्नम् इति सप स्नम स स्नमौ ततो न लघुपद गुणः भवति। इत्थम् एव अत्र गुणनिषेधः भवति। अनन्तरं वर्तते पर अन्तरङ्गं यथा उभये देवमनुष्या इत्यत्र प्रथम चरमत्यल्पार्ध कतिपय नियमाश्च इति परमपि विकल्पं बाधित्वा सर्वादिनी सर्वनामानि इति नित्यम् एव सर्वनामत्वं विभक्ति निरपेक्षत्वेन तस्य अन्तरङ्गत्वात्। तथा च अनन्तरं वर्तते यत् परशास्त्रम् अपवादशास्त्रं च। अत्र किं भवति यत् परात् अपवादो बलियान् यथा दधना दधने इत्यादौ परमपि अनेकालशित सर्वस्य इति बाधित्वा गीच्च इत्यत्र अपवाद अस्थि दधि सत्यक्षणाम् अनङ्गुदात्तः इति अनङ्ग अनन्त्यस्य जायते। अनन्तरं वर्तते यत् भवति नित्यात् अन्तरङ्गं
बलियो यथा ग्रामीणी कुले इत्यत्र ग्रामणी इति अवस्थायां इको अचि विभक्तौ इति नुमं ह्रस्व नपुंसके प्रातिपदिकस्य इति ह्रस्वे कृते अकृते च प्राप्तम् अतएव नित्यमपि बाधित्वा अंतरंगात ह्रस्व नपुंसके इति ह्रस्व नुमि कृते तु अजन्तत्व अभावात् ह्रस्वं न प्राप्नोति। अनन्तरं वर्तते यत् अंतरंग अपवाद एव। अंतरंग अपवादे किं भवति? अंतरंग अपवादो बलियान अतएव दैत्यारी श्रीश इत्यादौ परमपि सवर्ण दीर्घम अंतरंगात बाधित्वा आदगुण इति इकोयणच इति गुणे यणिच प्राप्ते अपवादत्वात् सवर्ण दीर्घः भवति इति शम।